किरणानन्दसन्धान भारताम्बा प्रियात्मजा उत्तिष्ठ अद्वैतबोद्धात्वम् कर्तव्यम् धर्मरक्षणम् कर्तव्यम् धर्मरक्षणम् कालडी ग्रामपूर्वाद्रिनवादित्यशुभोदय आर्याम्बा सुप्रजाचार्य ज्ञानकान्तिम् प्रसारय ज्ञानकान्तिम् प्रसारय से नगम जनता प्रबुद्धा उज्जीविता च तव सूक्ति भक्ति प्रसन्न हृदया निष्ठा आचार्य शङ्कर गुरो गुरु सुप्रभातम् आचार्य गुरो। कुरु सुप्रभातम् गीतार्थसार मकरं दमिलिन्दरूपः श्रीव्याससूत्र रचितामरवाच भाष्यः श्रुत्यम् प्रभाष्य आचार्य शङ्कर गुरु कुरु सुप्रभातम् आचार्य शङ्कर गुरु कुरु सुप्रभातम् साक्षा शिव तव मनोहररूपमेत्य आविर्बभूव हि सनातन एवम् जनः सतत मामनुते समन्तात् आचार्य शंकर गुरु कुरु सुप्रभातम् कुरु सुप्रभातम् चार्यपादकमलाचित चित्तभृङ्गः श्रीपद्मपाद इति सार्थकर्णामधेयः शिष्याग्रणीस्तव चिकीर्षति वन्दनानि आचार्य शङ्कर गुरो कुरु सुप्रभातम् आचार्य शङ्कर गुरो सुप्रभातम् कुरु सुप्रभातम् कुरु सुप्रभातम् त्वत्सूत्रभाष्यरचना रचिताज्यभाष्यः श्रीद्वारकामठमलङ्कृतवान् सशिष्यः तत् सम्प्रदायमधुनापि समाद्रियम् ते आचार्यशङ्कर गुरो कुरु सुप्रभातम् कुरु सुप्रभातम् विस्फारभोगिवरभोगतलस्य चाधः भेकी गता प्रसवमेव सुखम् कृता हि तत्रैव शृङ्गगिरिपीठमठ प्रतिष्ठा आचार्य शङ्कर गुरो कुरु सुप्रभातम् कुरु सुप्रभातम् पित्रर्चनातिथिविधौ खलु मण्डनस्य श्रीव्यासजैमिनिमुनी विधिनार्चितौ स्तः आकाशमार्गगम समागतोऽसि समागतोऽसि आचार्य शङ्कर गुरो कुरु सुप्रभातम् कुरु सुप्रभातम् गेहपार्श्वतलयो विवदन्ति कीराः वेदः स्वतः परत एव किमु स्वयं सोऽयम् स्वयम् भजति मण्डनपण्डितश्च आचार्य शङ्करगुरो कुरु सुप्रभातम् कुरु सुप्रभातम् कुरु सुप्रभातम् वादोपवादजितमण्डनमिश्रयेश सम्यक् त्वया समुपदिष्ट त्वाम् स्तौति शृङ्गगिरिपीठ सुरेश्वराक्षः आचार्य शङ्कर गुरो कुरु सुप्रभातम् कुरु सुप्रभातम् ब्रह्मोपदेशमहिते व पञ्चमाब्दे सर्वागमः सकलशास्त्रकलाश्च विद्याः सम्पेदिरे स्वयमहो परतत्त्ववेदि आचार्य शङ्कर गुरो गुरु सुप्रभातम् आचार्य शङ्कर गुरो गुरु सुप्रभातम् पञ्च पूर्वजलधे तटभासिताया नारायणस्य चरणे बदरी प्रदेशे संस्थापितम् विजयते ननुपीठयुक्तम् आचार्य शङ्कर गुरो गुरु सुप्रभातम् गुरु सुप्रभातम् प्रचारविषये खलु दीक्षितस्त्वम् सौरम् च सैवम् अथ वैष्णवभैरवाख्ये शाक्तम् त्वया गणपतेर्मतमादृतम् हि आचार्य शङ्कर गुरु కురు సుప్రభాతం కురుసు ప్రభాతం స్థాపితానివ్వార్య మహాంగాని పంచహి శృంగేర్యాం భోగలింగం చేపాలేలకాంతకం కేదార భక్తిలింగం క్షలింగం చిదంబరే కాంచీమే యోగలింగం సిద్ధిస్థానే జగద్ధి సిద్ధిస్థానే జగద్ధి సిద్ధిస్థానే జగద్ధితే दरिद्र्य दुःख परिपीडितया गृहिण्या भक्त्यर्पितामलकभैक्ष्यम् अहो गृहीत्वा अष्टापद आमलकवृष्टिवराम् अकार्षी आचार्य शङ्कर गुरो कुरु सुप्रभातम् कुरु सुप्रभातम् <Sessizia> वार्धक्यरोगपरिबाधितमातृदेव्या पूरयितुम् अद्भुतदिव्यशक्य पूर्णानदीम् स्वगृहमेव समानयस्त्वम् स्वगृहमेव समानयस्त्वम् आचार्य शङ्कर गुरो कुरु सुप्रभातम् कुरु सुप्रभातम् गुरुसुप्रभातम् श्रीनर्मदा जलमहाप्रलये च जाते सर्वम् जलम् निजकमण्डलुना प्रगृह्य भीति व्यपोह्य ननु रक्षितवान् प्रजास्त्वम् आचार्य शङ्कर गुरो कुरु सुप्रभातम् कुरु सुप्रभातम् कुरु सुप्रभातम् शास्त्रविषयान् हि समाचिनोषि संस्थापय सततमाचरणे स्वयम् तान् सत्ते जगद्गुरुपादार्हविशेषयोग आचार्य शङ्करा गुरु कुरु सुप्रभातम् कुरु सुप्रभातम् कुरु सुप्रभातम् त्य विष्णुगणनाथ महेश्वराम्बा सम्पूजिता समतया मत सामरस्ये तत्पञ्चदैवत समायतनम् प्रसिद्धम् आचार्य शङ्कर गुरु कुरु सुप्रभातम् कुरु सुप्रभातम् वेदप्रमाणमुपपाद्य विजित्य सर्वान् शास्त्रीयवादनमितान् विमतान् सभासु अद्वैतमार्गमलम् समदर्शयस्तु आचार्य शङ्कर गुरो कुरु सुप्रभातम्